ॐ नमः कृष्णवाससे शतसहस्रकोटिसिंहासने सहस्रवदने अष्टादशभुजे महाबले महाबलपराक्रमे अजिते अपराजिते देवी महाप्रत्यङ्गिरे प्रत्यङ्गिरसे अन्यपरकर्मविध्वंसिनी परमन्त्रोच्चाडिनी परमन्त्रोत्सादिनी सर्वभूतदमनी गें शौं प्रें ह्रीं क्रों मां सर्व उपद्रवेभ्यः सर्व आपद्भ्यो रक्ष रक्ष। ह्रां ह्रीं क्ष्रीं क्रों।